ஸ்ரீ குருப்யோ நமஹ. அனைவருக்கும் நமஸ்காரம். இன்று சங்கடஹர சதுர்த்தி. அனைத்து சங்கடங்களும் நீங்கி சகல மனோபீஷ்டங்களும் பூர்த்தியாக முத்கல புராணத்தில் உள்ள ஸ்ரீ கஜானன ஸ்தோத்திரம் பாராயணம் செய்யலாம். ஸ்ரீ கஜானன ஸ்தோத்திரம். ஸ்ரீ கணேஷாய நமஹ. गणेश हेरम्ब गजाननेति महोदरस्वानुभवप्रकाशिन् वरिष्ठसिद्धिप्रियबुद्धिनाथ वदन्तमेवं त्यजत प्रभीताः अनेकविघ्नान्तकवक्रतुण्ड स्वसज्ञवासिंश्च चतुर्भुजेति कवीशदेवान्तकनाशकारिन् वदन्तमेवं त्यजत प्रभीताः महेशसूनो गजदैत्यशत्रो वरेण्यसूनो विकटत्रिनेत्र परेश पृथ्वीधर एकदन्त वदन्तमेवं त्यजत प्रभीताः प्रमोदमोदेति नरान्तकारे षडूर्मिहन्तर्गजकर्णडुण्डे द्वन्द्वारि सिन्धोस्थिरभावकारिन् वदन्तमेवं त्यजत प्रभीताः विनायकज्ञानविघातशत्रो पराशरस्यात्मज विष्णुपुत्र अनादिपूज्या कुगसर्वपूज्य वदन्तमेवं त्यजत प्रभीताः वैरिञ्च्यलम्बोदर धूम्रवर्ण मयूरपालेति मयूरवाहिन् सुरासुरैः सेवितपादपद्म वदन्तमेवं त्यजत प्रभीताः करिन्महाकुध्वजशूर्पकर्ण शिवाजसिंहस्त अनन्तवाह दितौज विघ्नेश्वर शेषनाभे वदन्तमेवं त्यजत प्रभीताः अनोरणीयो महतो महीयो रवीश योगेश जज्येष्ठराज निधीश मन्त्रेश च शेषपुत्र वदन्तमेवं त्यजत प्रभीताः वरप्रदातर्ह्यदितेश्च सूनो परात्परज्ञानदतारवक्त्र गुहाग्रज ब्रह्मपपार्श्वपुत्र वदन्तमेवं त्यजत प्रभीताः सिन्धोश्च शत्रो परशुप्रपाणे शमीश पुष्पप्रियविघ्नहारिन् दूर्वाङ्कुरैरर्चितदेवदेव वदन्तमेवं त्यजत प्रभीताः धियः प्रदातश्च शमी प्रियेति सुसिद्धिदातश्च सुशान्तिदातः अमेयमायामितविक्रमेति वदन्तमेवं त्यजत प्रभीताः द्विधा चतुर्थी प्रियकश्यपार्च्य धनप्रदज्ञानप्रदप्रकाश चिन्तामणि चित्तविहारकारिन् वदन्तमेवं त्यजत प्रभीताः यमस्य शत्रो अभिमानशत्रो विदुद्भवारे कपिलस्य सूनो विदेहस्वानन्द अयोगयोग वदन्तमेवं त्यजत प्रभीताः गणस्य शत्रो कमलस्य शत्रो समस्तभावज्ञ च बालचन्द्र अनादिमध्यान्तभयप्रदारिन् वदन्तमेवं त्यजत प्रभीताः विभो जगद्रूपगुणेश भूमन् पुष्टेः पते आकुगतेति बोध कर्तश्च पातश्च तु संहरेति वदन्तमेवं त्यजत प्रभीताः। इति श्रीगजाननस्तोत्रं सम्पूर्णं। श्रीगुरुभ्यो नमः।